ओम पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गः निस्तरङ्गं चिद्व्योमस्फारनाद रुचिभिसरलसद्बिन्दुवक्त्रोन्मिमालम् आद्यस्पन्दस्वरूपी प्रसयति सकृदोङ्कारशुण्डः क्रियादृक् दन्त्यास्यूयं हठात्वः प्रदहतु दुरितं शमयतु दुरितं शक्तिजन्मा गणेशः दन्त्यास्यूयं हठाद्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः। संपदं नमो नमः नारायण नारायण द्वित्वादिनमहं व्याप्तवानामासम् संपदः सन्ततं भगवान दिनद्वयमहं यात्रायामासं तत्तु क्वचित् नागपुरमिति गतः। अहं सन्ततं जी सन्ततं चिल्लोचनेन सततम् अत्र ग्रन्थारम्भ हेतु अनुबन्धः एवं प्रस्तूयते। यदि पूर्णभावं लब्धुं चेतः शिवमीक्षितुम् अन्वये सद्भावम् अभीप्स्यते। चिल्लोचनेन सततं शिवम् ईक्षितुं भवतां चेतः तर्हि इमां समुपाध्वम् अस्य यः विचारः जातः। इदानीं हृद्गुहाम् अभिलषन्नहन्तया दिक्क्रिया पठ्यतां भविभक्। जी स्वामी चरण। हृद्गुहाम् अभिलषन्नहन्तया हृद्गुहामभिलषन्नहन्तया दृक्क्रिया वपुरदृक्क्रियापदम् दृक्क्रिया वपुरदृक्क्रियापदम् सन्दमेमि समभावदं शिवम् सन्तमेमि समभावदं शिवम् सख्यहानिरमुना हि सूयते। सख्यहानिरमुना हि सूयते। हृद्गुहाम् अभिलषन् अहन्तया दृक्क्रिया वपुरदृक्क्रियापदम्। अथ हृद्गुहाश्रिता अविद्याकार्या पूर्णाहन्ता रूपग्रन्थेः सर्वानर्थमूलभूतायाः छेदाय सर्वानर्थमूलभूतायाः छेदाय स्वतादात्म्येन शिवाद्वैतदृष्टिरूपां शिवप्रतिपत्तिम् आश्रयते। पुरा यदि चिल्लोचनेन सततं शिवमीक्षितुं तत्र शिवलोचनेन सततं शिवस्य यत् सद्भावः विमर्शः तत्र विमर्शः भवति। अनवरतं विमर्शः तत्र तस्मिन् कदानीमपि चैत्यकूटौ प्रवेशः न भवति। तादृशं चिल्लोचनेन सर्वत्र चिन्मयत्वं सद्वितीयत्ववर्ज्यः शिवं यदि भवताम् ईक्षितुं चेतः तर्हि इमां समुपास्यताम्। हृद्गुहाश्रित अविद्या कार्य अपूर्णाहन्तारूपग्रन्थेः सर्वानर्थमूलभूतायाः छेदाय हृद्गुहाम् अभिलसन् अहन्तया दृक्क्रिया पुरत स्वतादात्म्येन शिवाद्वैतदृष्टिरूपां शिवप्रतिपत्तिम् आश्रयते। अहन्तया पूर्णाहन्तायाः स्फारेण हृद्गुहायां पूर्णाहन्तायाः स्फारेण ये दृक्क्रिया वपुः अदृक्क्रियापदं सन्तमेमि समभावदं शिवं सख्यहानिरं माहि
इष्यति। अत्र अहन्तया हृद्गुहायां संविदरूप तादात्म्य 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 संविदरूप तादात्म्य विभ्रम मूलकेन अहं शब्द प्रत्यय गोचरत्वेन हृद्गुहां हृदयमेव अविद्यारूप तमः छन्नत्वेन संविदरूपाम् आवरकत्वेन च गुहा। हृद्गुहा इत्यस्य अत्र व्याख्यात्रिणा कश्चित् भिन्न एव अर्थः कृतः। हृद्गुहा यद्यपि तु योष्णुते सोष्णुते सर्वान् कामान् इति तैत्तिरीयाणां पाठः वर्तते, यो वेद निहितं गुहायां, किन्तु अत्र गुहायाम् इत्यस्य अर्थः हृदग्रन्थिः, यत्र हृदयग्रन्थिः वर्तते तस्य नाम भवति हृद्गुहा। अत्र हृदयग्रन्थिः भवति पराहन्तायाः संकोचात्मिका अपराहन्तायाम् अभिनिवेश हेतुभूता। तया हृदग्रन्थया हृदगुहायां हृदयम् अवेदरूप अविद्यारूप तमः छन्नत्वेन संविद्रूपात्मा आवरकत्वेन च गुहा। अत्र स्वसंविदाकारतया अवस्थितिः भवति शिवस्य, तत्र स्वरसतोऽपि भवति शिवस्य परा वाक् अविनाभूतस्य परावाक् अविनाभावभूतस्य शिवस्य स्वरतोऽपि ये तत्र स्वात्मा भेदेन पराहन्तारूपेण अभ्युपगमः भवति सर्वेषाम् आब्रह्मस्तमपर्यन्तम्। किन्तु हृद्गुहायां यद्भवति तत्र उपास्य ब्रह्मण किञ्चित् भेदालम्बन पूर्वकं भवति। तर्हि एव श्रीमद्भागवते उक्तम् उदरमुपासते यऋषि वर्तमसु पूर्वपदृशः परिसर पद्धति में हृदयमारुण योदहरम्। हृदये किंचित भेदाग्रह पूर्वकम ये महावाक् साक्षात् स्वात्मा भेदेन शिवत्वाभ्युपगमे असमर्थाः तेषां हृदयादिषु उपास्यत्वेन किंचित उपास्योपासक भावम् आसाद्य एव परमेश्वरस्य तत्र दृक्क्रिया वपुः तस्य भवति। वपुः इत्यनेनैव किंचित स्थौल्यं किंचित किंचित प्रमेयत्व सांकर्यं प्रतीयते। संविदरूपात्मावरगत्वेन च गुहा ताम गुहायां तमः छन्नत्वात् संविद्रूपस्य अत्र संविद्रूप इत्यनेन स्वसंविदाकारस्य आवारगत्वेन आच्छादकत्वेन हृदय गुहा तमश्छन्नत्वेन अभिलषन् परम प्रेमास्पदत्वेन कामयमानः अभिलषन् अहंतया। अतएव हृद्गुहा तादात्म्यात् दृक्क्रियावपुः स्वभावतो दृग्वपुः क्रियावपुश्च अहम शिवस्य सर्वदा चिदानंद इच्छा ज्ञान क्रियारूपत्वात् अदृक्पदं तत्र दृक्क्रियावपुः अदृक्क्रियापदम् दृक्क्रिया वपुः तत्र दृक्क्रिया शक्ति संवलितः शबलित शिवः वपुः अर्थात किंचित स्थौल्यं प्राप्नोति। तयेव तत्र चैत्यवर्जः चैत्य संकोच विनिर्मुक्तः अदृक् क्रियापदम् तत्र अदृक् क्रियापदं दृक्क्रियादिभ्यः यदृक्क्रिया शक्तीनां स्वातंत्र्य शक्त्यां स्वातंत्र्य शक्त्याः परमेश्वर अविनाभाव भूतात् स्वमहिम्नि शांत निस्प्रस्फुरन् निस्तरंगः निस्तरंग समुद्रवत् शिवः यदानीं स्थीयते तद्भवति सभवति तद्भवति क्रियापदम्। और किंचित उच्छलतया शिवस्य भवति अभिलषन् अहंतया दृक्क्रिया वपुः तत्र दृक्क्रिया वपुः अदृक्क्रिया पदम् दृक्क्रियावर्यं पदं दृक्क्रिया शरीरं सन्तमेमि समभावदं शिवम्। एनं समभावदं समभावं तत्र व्युत्थान और व्युत्थान संहार व्युत्थान प्रसर दशायां समत्वेन देशिकवर्यस्य तावान् भवति व्युत्थान दशायामपि और व्युत्थान दशायामपि यावान् प्रसरः भवति विश्वोन्मेष दशायां
विश्व संहारत कलिलावस्थायामपि तावानेव भवति। क्यों कथं भवति? नित्य सर्वदृक् स्वरूपत्वात्। परमस् प्रेमास्पदं कामयमानः अहम् अर्थात् महाकविः कालिदासः अत एव हृद्गुहातादात्म्यं दृक्क्रिया वपुः स्वभावतु दृग्वपुः क्रिया वपुश्च अहं शिवस्य सर्वदा चिदानंद इच्छा ज्ञान क्रिया रूपत्वात्। अदृक्क्रियापदं दृशो ज्ञानस्य क्रियायाः पदं विषयो न भवति। दृशः दृष्टु तथा भूतम्। स्वसंविदाकारतया स्वप्रकाशात्मनः दृक्क्रियापदादि अतीतत्वात्। तत्र दृक्क्रियापदं न भवति, अतएव अदृक्क्रियापदम् इति परमेश्वरः अत्र एवं विधा निरूप्यते। अदृक्क्रियापदं दृशो ज्ञानस्य क्रियायाश्च पदं विषयो न भवति इति अदृक्क्रियापदं स्वयं प्रकाश संविदरूपत्वेन आवेद्यं क्रियाकर्मत्वाभावेन च आकार्यं सन्तं कालत्रयाबाध्यत्वेन सद्रूपम्। सन्तमेमि समभावदं शिवम् एनं सन्तमेनं ततो विदुः। असन्नेव भवति असद्ब्रह्मवेद चेत् सन्तमेनं ततो विदुः। तैत्तिरीय श्रुति तात्पर्यम् अपि अत्र निगृहीतं वर्तते। सन्तमेमि समभावदं, समभाव प्रापकं शिवं, समभावप्रदं शिवं संततम संतम एति सद्रूपतया एवं। तो सद्रूपम किम? अकार्यं संतम कालत्रया बाध्यत्वेन सद्रूपम। अत्र सत् इति पदेन यद्यपि सद्रूपम अत्र सदादि विशिष्टम सदा सद विशिष्टम असद्व्यावर्तनाय सत् इति विशेषणं तत्र किं भवति? लक्षणया स्वरूप लक्षणया ब्रह्मणः निरूपणं भवति। सदादि विशिष्टं सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यादिवत्। आगमिकानां पक्षे अपि सत्तया शिवं कालत्रया बाध्यत्वेन सद्रूप, कालत्रय अबाध्यत्वेन सद्रूपम्। त्रिकालाबाध्यत्वात् सद्रूपं स्वाद्वैत दृष्ट्या स्वदृष्टुः समभावं स्वस्वाम्यप्रदम्। शिवः तत्र किं ब्रह्मैव भवति। ब्रह्मैव भवति। ब्रह्मविद् आप्नोति परं ब्रह्मैव भवति। ब्रह्मज्ञानेन ब्रह्मज्ञः यथा ब्रह्म एव भवति एवं शिवज्ञः शिवतत्त्वज्ञः स्वात्माभेदेन शिवम् अभ्युपगम्य शिव एव भवति। तो सन्तमेमि समभावदं शिवम्, समभावदं स्वात्मभावं वितरति परमेश्वरः। यतो हि परमेश्वर दृश्या नास्ति किमपि द्वैतं। पौर्वापर्यं यद्वा उच्चावचत्वम् उत्कृष्टत्वापकृष्टत्वं परमेश्वर दृश्या नैव भवति। तो तादृशं शिवं समत्वेन सदैव यथा स्वसंविदाकारतया सदैव प्रकाशमानं राजमानं शिवं स्वसंविदाकार भावं प्रापयति। सन्तमेमं समभावदं शिवं सन्तम् एमि। शिवं मलत्रय शून्यत्वेन तत्र कालत्रयावच्छिन्नत्वेन कालत्रय अनवच्छिन्नत्वेन सद्रूपत्वं। सन्तमेनं ततो विदुः। तो शिवं सद्रूपं शिवम् अहम् एमि प्रत्येमि। कालत्रय शून्यत्वेन मलत्रय शून्यत्वेन आणव मायीय कर्मणमल मल स्पर्श रहितत्वं मलानां मल संपर्क शून्यत्वेन परमेश्वरं शुद्ध संविद रूपम आमनाम इति स्वात्मत्वेन नित्य सन्निहितम् अपि अज्ञातत्वेन दूरस्थितम् इव स्वतादात्म्य दृष्ट्या प्रपद्ये। अत्र प्रपत्तिः नाम स्वात्मा भेदेन प्रपत्तिर्न भवति। यथा भक्त्यातिशयेन अतीव विरक्तस्य भक्त्यातिशयेन आवेशः जायते। हरे
केवलम् आत्मसात् कुरु। तो तत्र भेदाग्रह प्रपत्तिः नाम अत्र प्रपत्तिः तत्र षड्विधः शरणागतिः यद्वा प्रपत्तिः पादयोः निपातादि प्रपत्तिः अत्र नाभिप्रेता, किन्तु स्वात्म तादात्म्य दृष्ट्या प्रपद्ये। तत्र प्रपद्ये इत्यस्य जानामि यत् प्रत्यभिजानामि इत्यपि अर्थः व्याकरणदिशा साधितुं शक्यते। यतः अमुना सद्रूप शिवाद्वैत दर्शनेन पूर्णाहंतारूपेण सख्यहानिः हृदय गुहायां संविदरूपतादात्म्य विभ्रम रूपस्य आत्मसख्यस्य हानिच्छेदः सूयते उत्पाद्यते इति। ये सख्यहानि द्वासुपर्णा सयुजा सखाया समानं वृक्षं परिशस्व जाते। अत्र सखी सख्य भाव जीवशिवः परमशिवेन एकस्मिन्नेव अधिष्ठाने तत्र किंचित कर्तृत्व कंचुकितः परमशिव अकंचुकितः परमशिवः कंचुक और मलत्रय स्पर्शरहितः परमशिवः मलाखतः कंचुक अवच्छिन्नः जीवशिवः उभयोः एक समाने वृक्षे परिशस्व जाते द्वासुपर्णा सयुजा सखाया अनयोः सख्यहानिः एकस्तु सख्यहानि कश्चित् राम चैत्रः मैत्रस्य सखा। तो उभयोः किं भवति अर्धसम्बन्धात् सख्यहानिः भवति इदानीम् अर्धसम्बन्धात् यूयं यूयं वयं वयम्। अर्धसम्बन्धात् सख्यहानिः एक प्रकार एक विधा सख्यानि। द्वितीयः सख्यहानिः उभयोः तादात्म्यातिशयात्। अत्र भर्तृहरिः ये श्लोकः वर्तते रामसलाई महाभागा आवां वयं वयं यूयम् इत्यासीन् मतिरावयोः तद्भवति सख्यः तत्र मैत्र्याः अत्यधिक प्रगाढतया यदानीम् आवां वयं वयं यूयम् तत्र युष्मद् अस्मद् प्रत्ययोः भेद एव प्रगाढः प्रगाढ सख्य भावेन विगलितम्। किन्तु यत्र भवति सख्यहानिः तत्र सख्यहानिः द्विप्रकारा। एकस्तु भेदातिशयेन न जाने किमभूत् यस्मात् येनं यूयं यूयं वयं वयम् अर्थसम्बन्धात् यूयं यूयं वयं वयं तत्र सख्यहानिः। तो समाने तयोरन्य पिप्पलं स्वादुवत्ति एकस्य कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व संसारित्वं जीवशिवस्य परमशिवस्य नित्यशुद्ध बुद्ध मुक्त स्वभावस्य जीवशिवस्य उभयोः अत्यन्त वैषम्यात् सख्यहानिः। मैत्री समानात् अनिविच्छेद उभयोः अतीव वैषम्यात् मैत्री न भवति सख्यहानिर्न भवति। द्वितीया सख्यहानिः यदानीम् उभयोः भेद एव विगलितम्। यत् भेदस्यैव अवसरः नास्ति उभयोः समानाधिकरण्येन तत्तत् जीवैश्वर उपाधीनां निरासे कृते सति तदानीम् एक एव अवशिष्यते। तत्र द्विप्रकारा अत्यन्त अभेदेन सख्यहानिः द्वितीया अर्थ संबंधात् इदानीम् अर्थ संबंधात् यूयं यूयं वयं वयम्। तो अत्र महाकविना कीदृशी सख्यहानिः सख्यहानि अमुना हि दृश्यते। एकस्तु अविद्या दृक्क्रिया शक्ति अवच्छिन्नः दृक्क्रिया शक्ति संपृक्तः स्वातंत्र्य शक्ति शबलितः परमशिवः इदंकारास्पदत्व भ्रमेण यादृशः प्रतीतः तस्य परमशिवेन स्वप्रकाशात्मना सुसंविदाकारेण परमशिवेन यः तादात्म्यं यदानीम् अनुभूयते स्वात्मा भेदेन यदानीं परशिवस्याभ्युपगमः तत्त्वविज्ञानं वा भवति तदानीं ज्ञानेच्छा क्रिया दृक्शक्ति व्यवधानं वियति। तो अस्य ज्ञान क्रिया स्वातंत्र्य ज्ञान क्रिया दृक्शक्ति व्यवधाने असति तत्र कोऽपि अन्यः सद्वितीयत्वाभावात् न क्वापि सख्यं न तु तत्र सख्य भावः सख्यहानि अमुना हि सूयते। अत्र दृश्यते सूयते इति द्विप्रकारः। तत्र पाठभेदान् उत्पाद्यते। सख्यहानिः सख्यस्य हानिरुच्छेदः। सख्यः तत्र समानख्यातिः। पतञ्जलिः तत्र ये किं वर्तते
रामसरायजी सन्ति क्वचित् प्रस्थिता वा? रामचन्द्रमहाभागाः सन्ति। सख्यहानिर्भवति, समानख्यातयः सख्याः। एवम् आचार्य। ये सप्तमी तिथौ न पुनन्तो अस्मिन् मन्त्रे अस्य व्याख्यानं चेत् सप्तमी तिथौ न पुनन्तो इति अस्य वाम सूक्तस्य ऋचा वर्तते। एवम् एवम्। सख्यहानिः तु तत्र समानख्यातयः सख्याः। तत् समानख्याति किं वर्तते? समानख्याति तत्र यत्र सखायो सख्यानि जानते तत्रैषां लक्ष्मीर्निहिताधिवाचे। तत्र सखा इति पदस्य अर्थः मन्ये यत्र ग्रन्थकारेण भाष्यकारेण समानख्याति इति प्रोक्तम्। सत्यं। तो समानख्यातिः सद्वितीये सति एव समानख्यातिर्भवति। सत्यं। यदि सद्वितीयं तर्हि एव समानख्यातिः। सद्वितीयाभावे यत्र तत्र कः किं पश्येत्? एवं यत्र सर्वम् एवं सर्वम् आत्मैव सर्वं भवति। तो एवं स्वात्माभेदेन अभ्युपगमे सति सद्वितीयत्वापादकानां हेतूनां अभावे अन्यः कोऽपि तत्र नान्यत् पश्यति, नान्यत् शृणोति, नान्यत् विजानाति इत्यादि दशायाः प्रापकत्वेन तत्र सख्यहानिः। सख्यः सद्वितीयापेक्षा सख्यहानिः श्रूयते। सत्यमाचार्य। पूर्णाहन्तात्मभावेन कृत्रिमाहन्तया विना आत्मानमात्मना साक्षात् यः पश्यति स पश्यति। ये न जाने कुतस्मात् उदाहृतं रहस्यागमात्। तो कृत्रिमाहन्तया विना, कृत्रिम अहंता पराहंता शून्य प्रमातृत्वं मन्दरेण परिचिन्न प्रमातृत्वं विहाय पूर्णाहन्तात्मभावेन शिवस्य स्वात्मा भेदेन अभ्युपगमे कृते सति शिववत् अहमपि स्वप्रकाशात्मा स्वसंविदाकारः एवं यः आत्मना साक्षात् पश्यति स पश्यति तस्यैव दर्शनम्। अन्येषां तु केवलं दृश्य विभ्रममात्रम्। सत्यमाचार्य। दृष्टा प्रमेयकोटौ कदानीमपि नावरति। तो दृश्यः परमशिवः दृश्यः नैव भवति। यः परमशिवः दृश्यः दृश्यत्वावच्छिन्नः स परमशिव एव न भवति। एवम् उभयोः कदानीमपि उभयोः ऐक्याभावे तत्र अन्यथानुपत्तिः यत्र वर्तते। आत्मना साक्षात् यः पश्यति स पश्यति। अथ साम्प्रतं यः पश्यति आत्मन्येवात्मा, उपनिषदापि आत्मन्येवात्मानं यः पश्यति स पश्यति। शांतोदांत उपरतस्तितिक्षो विद्वान् श्रद्धावित्तो भूत्वा आत्मन्येवात्मानम् अनुपश्येत। सत्यमाचार्य। सत्यम्। सति दृग्दृश्य विभागे तत्र सख्यभावः। विगलिते दृग्दृश्य भेदे केवलं तत्र चिल्लोचनेन चिदात्मना अवस्थितः शिवः यदि सात्मा भेदेन अभ्युपगम्यते तर्हि स तु तत्र सख्यहानिः सद्वितीय सहिष्णुः सख्यभावः तत्र नावशिष्यते। तो संयुक्तयोः आगमोक्त षडध्वनाम् अभिन्न निमित्तोपादानत्वं वर्णयन् तौ अभीष्ट सिद्ध्यर्थं ध्यानचित्रया बुद्ध्या प्रपद्यते। याहमित्युदिता वाक्परा च सा यः प्रकाशलुलितात्मविग्रह यौमिथः समुदिताओ विहंमुखौ। पठ्यताम् ओ बबीज। जी स्वामी जन्ना। याहमित्युदित वाक्परा च सा यः प्रकाशलुलितात्मविग्रहः
यौ मिथः समुदिता विहौन्मुखौ यौ मिताः समुदिता विहोन्मुखौ औषधध्वपितरौ श्रये शिवौ। तौ षडद्वपितरौ श्रये शिवौ। अत्र अस्मिन् आगमरहस्यम् अत्र उच्यते। तो आगमरहस्यम् अत्र कथं प्रतिपाद्यते? सर्वादौ षडध्वपितरौ श्रये। षडध्वपितरौ षडध्वेषु षडध्वप्रपञ्चे अध्वत्रयं भवति प्रकाशात्मः, अपरः भागः भवति, अपरः अध्वत्रयं भवति विमर्शात्मः। तो उभयोः ऐक्यं, तत्र प्रकाशात्मः शिवेन अधिष्ठितम् और विमर्शात्मः शिव शक्त्या अधिष्ठितम्। तो यौ मिथः समुदिताौ इहोन्मुखौ, तो तत्कथं समुदितौ? या अहमित्युदितवाक् परा च सा परावाक्, या प्रकाश विमर्श महाप्रकाश महाप्रकाश विमर्श सामरस्यात्मिका भवति परावाक्। सर्वादौ परावाची सर्वं मयूराण्डरसन्यायेन सम्पूर्णं अध्वप्रपञ्चं वा षट्त्रिंशत् तत्त्वात्मकं सृष्टिप्रपञ्चं वा तत्सर्वं तस्मिन् अव्यक्तरूपेण कलिलावस्थायां निगृहीतं वर्तते। वट दृष्टान्ते यथा वटस्य वटवृक्षं महानाकरः वटवृक्षः एकस्मिन् वटधान्यकणिकायां निहितं भवति। तो एवमेव परावाचि सम्पूर्णं सृष्टिप्रपञ्चं निहितं भवति। सा परावाक् या अहम् इति उदितवाक् परा च सा अहमर्थरूपिणी भवति परावाक्। अहं विवर्षात्मिका परावाक्। अकारमारभ्य हकार पर्यन्तानां वर्णाक्षराणां प्रत्याहृतं प्रत्याहारः भवति अहमर्थः। तत्र तस्मिन् सकार पर्यन्तम् अस्य सा परावाक् प्रकाश लुलितात्म विग्रह। प्रकाशेन लुलितो विच्छुरितोः विच्छुरणं प्रकाशस्य प्रसारः भवति। तेन प्रकाश लुलितात्म विग्रह प्रकाशस्य अतिरेके श्रूयताम्। अत्र परावाची प्रकाशः यतो हि अर्थ शब्दार्थयोः समरसी भावः भवति परावाची, किंचित् प्रकाशस्य उच्छरणं प्रकाशेन लुलितं प्रकाशेन लुलितात्म तत्र प्रकाशात्मकः विग्रहः भवति। तत् प्रकाशात्मकः कथं? यतो हि आत्मविग्रह प्रकाशस्य किंचित् उच्छूनतायाः प्रकाशस्य किंचित् अतिरेकेण वर्तते। अतएव सब प्रकाश अतिरिक्त प्रकाशात्म विग्रह, यद्यपि तत्र सामरस्यम् अखंड महाप्रकाश विमर्श सामरस्यात्मिका अवस्था भवति परावाक्, किंतु तत्र किंचित् शिशिक्षोन्मेषेण पश्यन्ती दशायां किंचित् बहिर्मुखतया अवस्थितिर्भवति। तत् भवति प्रकाश लुलितात्म विग्रह। यद्यपि प्रकाशस्य परावाची केवलं स्वप्रकाशात्मना अवस्थितिः, यदानीं विग्रह अर्थात् किंचित् उच्छलत्तायाः सशिक्षायाः उन्मेषः भवति, तदानीं प्रकाश लुलितात्म विग्रह अर्थात् प्रकाश एव प्रकाशस्यैव प्राधान्येन तत्र विमर्शस्य किंचित् विमर्शः नहीं प्रकाशस्य एव प्राधान्यं तत्र भवति। नो चेत् विग्रहात्मकत्वं न भवति। मूर्तं किमपि विग्रह यद्वा तत्र मूर्तिः तत् न संभवति। यौ मिथौ समुदितौ इहोन्मुखौ तदानीं प्रकाश विमर्शयोः शब्दार्थयोः किंचित् पार्थक्यं किंचित् किं भवति। द्विदलन न्यायेन पश्यन्त्यामङ्कुरीभूय परायामङ्कुरीभूय पश्यन्त्यां द्विदलीकृत। परायां यथा एक शब्दार्थयोः अविनाभावभूता स्थितिर्भवति, पश्यन्त्यां द्विदलीकृत। पश्यन्त्यां शब्दार्थयोः ईषत् स्फुटनं भवति। शब्दार्थयोः किंचित् किंचित् वैषम्यं भवति, किंचित् पार्थक्यं भवति। यो मिथः समुदायित इभोन्मुखौ तत्र प्रकाशात्मकः विमर्शात्मिकाया भगवत्या प्रकाशात्मनः परमेश्वरस्य तत्तत् अध्वसम्बन्धात् उभयोः
औन्मुख्यम भवति। यो मिथः समुदितौ इह औन्मुखौ तौ षडध्व पितरौ श्रये शिवौ। षडध्व पितरं षडध्व प्रपंचस्य पितरौ तत्र सृष्ट्यादि हेतु। अत्र शिवः षडध्वातीतः, स एव शिवः षडध्वं यदानीं व्याप्नोति स एव शक्त्याकारः भवति। शिवयोः अविनाभावात् षडध्वेपि यद्यपि षडध्व व्याप्त्यापि शिवः शिव एव भवति, अतएव षडध्वावच्छिन्नं षडध्वातीतः उभयोः औन्मुख्य व्यपेक्षया अत्र कालिदासेन प्रोक्तं षडध्वपितरौ श्रयं श्रये शिवौ। षडध्वपि यदि केवलं प्रकाशाध्वमात्रं तत्र प्रकाशस्य तु तत्र प्रकाशे तु नास्ति किमपि भेदसहिष्णुत्वं प्रकाशे न भवति। तत्र नन्त्रनम्य भावः आश्रेय आधाराधेय भावः न भवति, तो कः कम् आश्रयेत। अतएव उभयोः ईषत् उन्मुखयोः षडध्वपितरौ षडध्वजनकौ शिवयोः एव आश्रयणं महाकविः स्वीकरोति। ये एतावता किम् अभूत् पदसंगति। इदानीम् अस्य व्याख्याम् अवलोकयामः। या विमर्शरूपा शिवा अहमित्युदिता अहं शब्दाभिलाप्य अहमिति प्रत्ययेन विमृश्यमाना च वाग्रूपा सा एवकारे च शब्दः। या अहमित्युदिता वाक् परा च सा। परायाः तत्र परा एव वाक् एकेन परा अंकुरीभूत अविभक्ता तु सा रूपा पश्यन्ति एक वर्तते यस्मिन् अस्मिन् भर्तृहरिकारिकायां सूक्ष्मा वाग् अनपायिनी। सूक्ष्मा वाग् अनपायिनी सा सूक्ष्मा वाग् परा वाग् एव पश्यन्ति मध्यमा वैखर्यादि दशासु संप्राप्ताः परा एव भवति। तस्यां कश्चिदपि तस्मिन् परावाचि विकारादिकं न भवति। यतु अतएव विवर्तितं विवर्तते अर्थभावेन प्रक्रिया जगतः यथा, तो तत्र विवर्तः भवति। परावाक् एव पश्यन्त्यादि दशामापन्ना विवर्तते। परा यथावत् तस्य परा वागात्मकं स्वरूपं यथावत् भवति। तो एवं अहम अभिलप्य अहमिति प्रत्ययेन विमृश्यमाना च वाग्रूपा सा च सैव। पुरा प्रोक्तम् अहमर्थ एव तत्र परावाचि अहमर्थः सर्वं व्याप्नोति। अहमस्मीति सर्वेषां प्रत्ययः भवति, न अहमस्मीति न कस्यापि प्रत्ययः भवति। एवकारार्थे च शब्दः यद्वा साव तत्र अवधारणार्थं। या परा च सा चकारेण चकारः अत्र सावधारणार्थम् एवकारे च चकार शब्दः सा एव परावाक्। एतावता प्रथम पंक्तौ किं प्रोक्तं विमर्शाध्वं निरूपितम्। यह प्रकाश लुलिता विमर्शाध्वे किं भवति वर्णाध्वः पदाध्वः और अपरः मंत्राध्वः। तो एतेषां वर्ण मंत्र पदम तृतीये भवति यह प्रकाश लुलितात्मविग्रह। तत्र प्रकाशाध्वः भवति लुलित प्रकाशस्य लुलितात् उच्छरणं प्रकाशस्य विच्छुरणं व्याप्तिः यत्र अतिरिच्यते तद्भवति प्रकाश लुलितात्म विग्रह अर्थात तत्वाध्व कालाध्व भुवनाध्व। एवं भुवनाध्वम अध्व प्रकाशाध्व विग्रह तो उभयोः सामरस्यं वर्तते। प्रकाशाध्वात्म विमर्शाध्वभावम् आपन्नायाः विमर्शशक्तेः भगवत्याः प्रकाशभावं प्रकाशाध्वभावं प्राप्तस्य परमशिवस्य उभयोः शिवयोः यः औन्मुख्यं यत् समुदितं तौ षडध्वपितरौ शिवौ श्रये। अत्र तथा भूतः आत्मविग्रहो विच्छुरित एवं मिति एवं इह जगति सर्गात् प्राक् यौ पूर्वोक्तौ शक्तिशिवौ उन्मुखौ सर्गोन्मुखौ सन्तौ मिथः समुदितौ तौ षडध्वपितरौ षडध्व नाम भिन्न निमित्तो अभिन्न नाम
भिन्न निमित्तोपादानत्वेन तत्र नाम षडध्वनाम् अभिन्न तत्र षडध्वनाम् अभिन्न निमित्ते एवं विच्छेदः स्यात् अभिन्न निमित्तोपादानत्वेन पितरौ माता पितरौ जनकौ इति यावत् तान् तौ श्रये केवलं प्रकाशस्य स्वात्मा भेदेन अभ्युपगमः प्रतिविज्ञानं वा शक्यते विमर्शशक्तिः तत्र विमर्शशक्तिः अपि तस्याः समाश्रयणेन यद्यपि प्रकाशात्मकस्य परमशिवस्य प्राप्तिर्भवति तो तथापि तत्र स्वात्मा भेदेन न भविष्यति किंचित् भेदाग्रहपूर्वकं भविष्यति उभयोः सामरस्यात्मकत्वेन उभयोः अविनाभावं पुरस्कृत्य यदि आश्रयणं भवति तदैव अध्वातीतं प्रपञ्चं स्वात्मा अभ्युपगन्तुं शक्यते अध्वातीतं परमेश्वरम् अभ्युपगन्तुं शक्यते। तो ये अस्य उपरि साधारणतया त्रिकशास्त्रे प्रत्यभिज्ञाशास्त्रे तु भवति अनुत्तर एव शिवतत्त्वस्य उपरि अनुत्तरः एव मन्यते अध्वातीतो भवेत् शिवः तो अध्वातीतः यः शिवः स शिवः शक्ति संपृक्तः भवति शक्ति सबलितः भवति नो चेत् तस्य आत्मनः शिवत्वम् अपि स न जानीयात् लोष्टपाषाणादिवत् जड़ स्यात् इति प्रत्यभिज्ञादार्शनिकाः पितरौ माता पितरौ जनकौ इति यावत् शिवौ शिवा च शिवश्च शिवौ स्त्रीपुंवच च इत्येकशेषः सर्वाभीष्ट सिद्धये बुद्ध्या समाहितया श्रये प्रपद्ये श्रद्धानश्च निरूपिता आगमेषु वर्णकलापदं तत्त्वं मन्त्रो भवनमेव च इत्यद्य षट्कं देवेशी भाति त्वयि चिदात्मनि सौभाग्यहृदये त्वयि चिदात्मनि अध्वषटकं भाति यदि अध्वान्तरवर्ती शिवतत्त्वे शक्तितत्त्वे परिमितं षडध्वं स्यात् चेत् तदानीं कदानीं अध्वातीतं परमशिवं जनाः अभ्युपगन्तुं न शक्ष्यन्ते शक्तितत्त्वं षडध्वशतकेन भरितं शक्तितत्त्वं ज्ञात्वा तमेव शक्तितत्त्वं शिवेन अविनाभावभूतां ज्ञात्वा जनाः तत्र आश्रयणं प्रपद्ये आश्रयः नाम अत्र आश्रयः अत्र कश्चित् तौ षडध्व आश्रये नाम तस्य स्वात्मा भेदेन विमर्शे अर्थे आश्रयः वर्तते अथ सर्गादौ शक्त्या समालिंगितः शिवः स्वाश्रितया सुधाकलया शक्तिं तर्पयन् सर्वं परिपूर्णं भारूपं पयोधिं जगत् सर्गाय विक्षोभये तौ षडध्व पितरौ षडध्व इत्यस्य सृष्टिः कथं भवति तत् आगमान्तरेभ्यः मंडलन्यायेन तत्र प्रतिपाद्यते सर्गादौ शक्त्या समालिंगितः शिवः स्वाश्रितया सुधाकलया शक्तिं तर्पयन् परिपूर्णं भारूपं पयोदधिं जगत् सर्गाय विक्षोभयन् मंदरायत इति आगमोक्तमर्थं विशदीकरोति रुद्रमंदर कर्मक स्वकर्तृ भजनोपन्यास मुखेन तो भवसागर रुद्र मंत्र स्वशक्ति रूप भारूपपयोधिं जगत् सर्गाय तस्मिन् क्षोभम् उत्पाद्य तस्यां क्षोभम् उत्पाद्य त्रिगुणात्मिकां वा षडध्वात्मिकां वा प्रकाश विमर्शात्मिकां वा खड्त्रिंशत्तत्त्वात्मिकां वा जगतीं सृष्टुकामः तस्मिन् शिक्षोन्मेष संपन्नः भगवान् शिवः स्वयं तस्मिन् मंदर यथा मंधाचलः समुद्रमंथने प्रयुक्तः तद्वत् पयोधिः शक्तिरूपिणीं पयोधिं परिभाव्य और तस्य मंथानं कुर्वाणः भगवान् शिवः रुद्रमंथर कर्मक स्वकर्तृभजनोपन्यासमुखेन तादृशं रुद्रम अर्थात शिशुक्षुन् पुरा संपन्नः शिवः स्वमहिम्नि अवस्थितः विश्रांति दशामापन्नः शिवः आसीत् तस्य स्तवनं कृतं तदनन्तरम् उभयोः एव
स्तवनं विहितं तदन इदानीं रुद्रमन्दर मन्धाजल रूपेण भगवान् रुद्रः शक्तिरूप विमर्शसागरं चित्सागरम् आलोडयति। तादृशं तर्पणसुधा कलाश्रयं रुद्रमन्दरं स्फुटं भजे। श्रवणं जी स्वामी जी। शक्तिनेत्र परिणद्धमास्थितं शक्ति नेत्र परिणद्धमास्थितम् पूर्णभामय पयोधिमन्थतां पूर्णभामयपयोधिमन्तताम् देवी तर्पणसुधा कलाश्रयं देवी तर्पण सुधा कलाश्रयम् रुद्रमन्दरमहं स्फुटं भजे। रुद्रमन्दरमहं स्फुटं भजे। मन्दर इति मन्थर एव तत्र अस्य मन्थाचलः मन्दराचलः इति अस्य बहवः पर्यायाः सन्ति। नेत्रं भवति यथा शक्तिनेत्रं, इदानीं यथा अत्र रूपकं वर्तते कस्य समुद्रमन्थनस्य। समुद्रमन्थने कूर्मपृष्ठे मन्थाचलः तस्योपरि भगवान् उपविष्टः, वासुकिः नेत्ररूपेण तस्य तं मन्थाजलं परिवेष्टते और देवाश्च असुराश्च अर्थात वृत्ति असुराः भवन्ति प्रायशः। असुरा नाम असुरीय लोकेषु ये निवसन्ति ते रुद्रादि पिशाचान्ता पशवः परिकीर्तिता ते भवन्ति रुद्र इति भुवनात् अधस्तनीया भवन्ति पशवः असुराः रुद्रादयः ते कालाग्निपर्यन्तं ते रुद्रा भवन्ति। तस्य उपरि सकलादिषु प्रायशः मनुष्याः भवन्ति। विद्यातत्त्वम् आरभ्य शुद्धविद्याम् आरभ्य शिवपर्यन्तं तत्र किं भवन्ति विज्ञानप्रलयाकल विज्ञानाकल मन्त्रा मन्त्रमहेश्वराः शक्तिः शिवाः एवं विधाः तत्र अणवः निवसन्ति। तो शक्तिनेत्र परिणद्धमास्थितम् अत्र उपरि यथा शक्तिसञ्चालनेन यथा शक्तिरूपी नेत्र परिणद्धं शक्तिरूपेण संधान रज्ज्वा मन्थाचलं किम् आलोड्यमानाः यत्र देवी तर्पणसुधा कलाशयं ततः एकः सुधायाः सुधाकला नाम स्वपरिणद् ह्रीं शक्ति डाकिन्यादि नवात्मना भावयन् तर्पयन्। तो स्वशक्ति तर्पण सुधा कलाश्रय सुधा अमृत रूप कला चंद्रमा तेन तर्पणपरः रुद्रमन्दरं रुद्ररूपी मन्थाचलम् अहं भजे। प्रथमे श्लोके भगवान् रुद्रः शिवः षडध्वपितरौ द्वितीये षडध्वपितरौ उभयोः सामरस्यम् अभिष्टुतम्। इदानीं रुद्रः मन्थाचलेन रुद्रं परिकल्प्य मन्थराचलरूपेण तत्र विमर्शरूपशक्ति ज्ञान निर्मथनाभ्यासात् पापं दहति पाशं दहति पंडितः। तो एवं रुद्र रूपी मंथाजलम और शक्ति नेत्रेण शक्ति रज्ज्वा निबद्धः और वृत्ति भी विमर्शाकार वृत्ति भी और उभाभ्याम उभय विधाभ्याम वृत्तिभ्याम आकर्षितः आकर्ष्यमाणः यदानीं पूर्ण भावमय पयोधिनिधि पूर्ण भावमय पूर्णाहंता रूप समुद्रम यदानीं निर्वध्यते निर्वथन समुद्रस्य मंथनं कुर्वन्ति तदानीं ततः किं निर्गच्छति चंद्रमा। तो तेन चंद्रमसा अत्र ये बाह्य चक्रार्चनं कुर्वन्ति तो विशेषार्घ्य पात्रे कर्पूर शकलम दीयते तस्य नाम भवति चंद्रशकलम। तेन चंद्रशकलेन विशेषार्घ्यपात्रे चंद्रशकलम निक्षिप्यते तदनन्तरं तेन अभिमन्त्रितेन विशेषार्घ्यपात्रेण श्रीचक्रात्मिकाया भगवत्याः तर्पणं क्रियते। श्रीचक्रमपि षडध्वभरितम्। षडध्वनां श्रीचक्रे षडध्वभरितं चक्रं चिन्तयेत् सर्वसिद्धये एवं तंत्रागमेषु लिखितं तस्मिन् चक्रे श्रीचक्रे षडध्वनां षडध्वभरितं चक्रं भवति। तो तस्य तर्पणं क्रियते। देवी तर्पणसुधा कलाश्रयं देवी इति सम्बुध्यन्तं तर्पणसुधा कलाश्रयं तस्मिन् यत् चन्द्रशकलं यथा विशेषार्घ्यपात्रे देव्याः तर्पणादि विधौ निक्षिप्यते तथैव समुद्रमन्थनरूपी
तत्र अस्य मन्थने यः समुद्र यः चन्द्रमा समुत्पन्नः तस्य सुधायाः कलायाः आश्रयं आश्रयं तं रुद्रं यः कलाम् आश्रयति भाव तत्र सगुणरूपे शिवस्य उत्तमांगम अलंकरोति चंद्रमा। तो समुद्राद उत्पन्नः चंद्रमा यथा यः रुद्रस्य यम यस्य रुद्रस्य उत्तमांगम अलंकरोति तादृशं रुद्ररूपमन्थरम् अहं स्फुटं भजे। यस्य पदसंगति एवं भविष्यति। तर्पण सुधाकलाश्रयं शक्तेः तर्पणीया सुधाकला तदाश्रयं स्वाश्रिता सुधाकला स्वपरिणध्रीं शक्तिः डाकिन्यादिनवात्मना भावयन्। तद् एका एव शक्तिः डरलकसः। अत्र तु डाकिन्यादि येषां क्रमः भिन्नं वर्तते। अस्मिन् क्रमे अग्रे अस्य अध्ययनं कुर्मः। इदानीं श्रीविद्याक्रमे तु डाकिनी रागिनी लागिनी कागिनी यागिनी हागिनी सागिनी एवं एव क्रमः स्वीकृतः महाकविना। तत्र मन्ये अस्य कश्चित् भिन्न अध्यायाः क्रमे एतासां योगिनीनां क्रमः किञ्चित् भिन्नं वर्तते। एतान् तर्पयन् रुद्रमन्थर रुद्र एव मन्दरः तन्नाम्ना पर्वतः तमहं स्फुटं ध्यानेन स्वहृदये प्रादुर्भूतं भजे समाविशामि इत्यर्थः। अत्र भजनं नाम समावेशः, पूर्णाहन्ताया समावेशः। सुधाकलया शक्तिस्तर्पणं चोक्तं योगिनी हृदये पूजा संकेत निरूपण प्रकरणे। विधिते तु पुनर्द्रव्ये षोडशेन्दुकला यजेत। तो पुनर्द्रव्ये द्रव्ये तत्सर्वम् तत्र अभिमन्त्रणादिकं कृत्वा षोडशेन्दुकलाः यजेत। अमृतेशीं च तन्मध्ये भावेति च नवात्मना। अमृते अमृते अमृतोद्भवे अमृतेश्वरी अमृतं श्रावय श्रावय इत्यादि मंत्रेभ्यः अमृतेश्वर्या भावना करें। तंत्र नवात्मना तो देवी तर्पये धातु देवता। धातु देवता धातु देवता भवति। ये योगिनी हृदयं भवति विश्वसारी तंत्रस्य वामकेश्वर तंत्रस्य भागः अंतर वामकेश्वर तंत्रे। तो नवात्मता नवयोगिनीनां नवशक्तीनां धातु देवता। अत्र धातुनाथानां यद्यपि अत्र पूजा संकेते तत्र डागिनी रागिनी हागिनी लागिनी यागिनी सागिनी त्वग अजृग मांस मेदो मज्ज अस्थि मज्जा शुक्ल धातूनाम् अधिदेव्यः एतासां तर्पणस्य विधानं वर्तते। किन्तु अग्रे स्वयं अस्मिन्नेव काव्ये योगिनीनां क्रमः भिन्नं वर्तते। आनंद भैरवं वोषडन्तेन च तर्पयेत। व्याख्यातं च एदम् अमृतानन्दनाथेन षोडशेन्दुकला यजेत क्रमाद अकारादि षोडश स्वरात्मिका। तो षोडश स्वरात्मिका कला केवलं तद्धातु संबंधिनी विशुद्धि चक्राधिष्ठिताः ये आदि विसर्गान्ता षोडश कलाः भवन्ति। तदुक्तं स्वच्छन्द संग्रहे आदिकाद्यन्तिका सौम्या कला षोडश कीर्तिता। तो आदि ककारादि काद्यन्तिका सौम्या कला षोडश कीर्तिता तासां नामानि वक्ष्यामि शृणु सर्वांग सुंदर अमृता मानदा पूषा पुष्टि प्रीतिर्महेश्वरी रेवती रेमती चैव श्रीकांति शसुधा तथा। यद्यपि अस्माकं क्रमे अमृता मानदा पूषा तुष्टि पुष्टि ये किं वर्तते रामसलाई महाभाग। अत्र भेदः क्रमभेदः वर्तते। तथापि क्रमभेदे सति अपि एक एव प्रसंग तत्र बहुभेदः नास्ति। नाम एव भेदः। अभिनवगुप्ताचार्यः लिखति माहेश्वर अभिनवगुप्ताचार्यः तंत्रालोके लिखति कि अत्र देवीनां नामादि भेदः तत्र बहु विवादः मा भूत्। नामादि भेदेषु न यत्कमपि तत्र एक एव जनाः भिन्नेन भिन्नेन नाम्ना तत्र संबोध्यते। तत्र यहापि नामस्य अत्र आग्रहः नास्ति। तंत्रालोके एवं लिखितम्। यहापि अमृता मानदा पूषा तुष्टि पुष्टि शुभेश्वरी कीर्ति कांतिश्च एवं पूर्णामृता एवं आहत्य 10 कला भवन्ति। अत्र रेवती रीमती श्री कांति सुधा ज्योत्स्ना हेमवती छाया संपूरिता
रामा श्यामा इति कलानाम् अविधानानि सन्ति। लौकिक्याः लोकलोचनतर्पणहेतुभूतायाः सुधाप्रधानायाः चंद्रकलायाः आश्रयो रुद्र इति पुराणादियुक्तं न विस्मर्तव्यम्। तो एकस्तु रुद्रः समुद्रात् यथा समुद्रात् निर्वथनेन चंद्रमा समुत्पन्नः तत्पुरा एव प्रोक्तम्। कालिदास चंद्र इत्यनेन स चंद्रः कालिदासः स्वयं मामेव चंद्रः इति पुरा कालिदासः प्रतिज्ञातवान्। अपरः चंद्रः यः एकश्चंद्रः शिवस्य जटामकुटम् अलङ्करोति चंद्रशकलम्। तृतीयः भवति ये तत्र अमृता मानदा तुषा पुष्टि तुष्टि रति धृति इत्यादि विशुद्धि चक्र संबंधी विशुद्धि चक्रस्य षोडशदलेषु एतासाम् अकारादि अहकार वर्णाक्षराणाम् अधिष्ठात्र्यः भवन्ति। आसामपि तत्र चंद्रमा चंद्रशकल इति पदेन उल्लेखः कृतः। सुधा प्रधान तत्र सुधादेवी सामान्य विशेषर्घ्यपात्रे सुधादेवी आवाह्यते। अमृतपिशित कलशहस्तद्वया सुधादेवीं तर्पयामि। तस्य सुधादेवी ये पुरायत मूले लिखितं तर्पण सुधा कलाश्रयम् अत्र श्रीचक्रार्चनादौ सुधादेव्याः एव अत्र उल्लेखः भवितुं शक्नोति। आनंद भैरवं वोषणन्तेन च तर्पयेत्। अच्छा अस्य जातः लौकिक्या लोकलोचन तर्पण हेतुभूतायाः सुधा प्रधानायाः चंद्रकलायाः आश्रयो रुद्र इत्यपि। और तृतीय जो चंद्रः यद्भवति यच्चंद्र भगवतः परमेश्वरस्य जटामकुटम् अलङ्करोति सच चंद्रः अत्र सुधा इति पदेन सुधा शकल तर्पण सुधा कलाश्रय इति पदेन निर्दिश्यते। यतो हि मंदर प्रायशः यतः चंद्रमा कश्चित् अचलस्य पर्वतस्य पृष्ठतः उदीयमानः चंद्रः भवति एवमेव शिवस्य जटा मकुटम् अलङ्कुर्वाणः चंद्रशकलं सर्वेभ्यः अतीव स्तूयते। एवं अतएव कालिदास अतएव अत्र प्रोक्तं रुद्रमन्दर अहं स्फुटं भजे। तर्पण सुधा कलायाः आश्रयः यस्य उत्तमाङ्गः तादृशं रुद्ररूपमन्दरम् अहं भजे। तत्र भज सेवायां भज इति भज शब्द भज पदस्यपि बहवः भज धातोः बहवः अर्थाः सन्ति। तेषु कमपि अन्यतमम् अर्थः कश्चित् अन्यतमः अर्थः अत्र प्रयुज्यते। भजे भजामि सेवे यजेत लौकिक साम्प्रतं सर्वात्मकं चित्तत्वं हार्दाकाशे बुद्ध्या परिच्छिद्य नमति। सर्वादौ अत्र स्थूल क्रमेण अवतार क्रमेण सूक्ष्म कारणावस्थापन्नः सूक्ष्मावस्थापन्नः स्थूलावस्थापन्नः तत्र परमेश्वरस्य तत्तत् संसर्गोपाधि भेदेन परमेश्वरस्य तत् अधिकार भेदेन यादृशं रूपं यादृशेन जनैः जनानां बोधगम्यः स्यात् बुद्धिगम्यः स्यात् तादृशं रूपम् उत्तरोत्तरं ज्ञापयिष्यति। यो भवति वा यस्तथेश्वरो यो भवति यस्तथेश्वरो यो भवति यस्तथेतरो अच्छा तथेतरो यो भविष्यति पृथक् क्रियो जनः यो भविष्यति पृथक् क्रियो जनः तत्र यो धर्महन्तया तत्र यो धर्महन्तयैक्या ऐकया सन्तमस्मि हृदिरन्ध्र आनतः सन्तमस्मि हृदिरन्ध्र आनतः। आदौ पुरा किं प्रोक्तमासीत् त्रिकालातीतत्वं त्रिकालाबाध्यत्वं को प्रोक्तं त्रिकालाबाध्यत्वं प्रोक्तमासीत् समभावदं शिवं दृक्क्रिया वपुर दृक्क्रियापदं सन्तमेमि समभावदं शिवं। तत्र सन्तमेमि
समभाव इत्यत्र शिवस्य त्रिकाला अनवच्छिन्नत्वं प्रतिपादितम्। अत्र त्रिकाल व्याप्तिः अपि प्रतिपाद्यते। यो भवत् पुरा यद्भवत् अत्र सृष्टेः सृष्टिश्रोन्मेषात् पूर्वं यः आसीत् अभवत् भवति इदानीं सृष्टिं व्याप्नोति प्रपञ्चावच्छिन्नत्वेन अध्व व्याप्तम् अध्वानं षडध्वं व्याप्य यः स्थितः यो भवति यश्च यः तथा इतरो यो भविष्यति यश्च अग्रे भविष्यति। त्रिकाला अनवच्छिन्नत्वं प्रतिपाद्य इदानीं त्रिकालेषु व्याप्तिम् अनुसन्धाय यः व्याप्ति त्रिकालेषु व्याप्तः पृथक्क्रियो जनः तत्र यो धर्महन्तयैकया एकया अहन्ता यो तत्र एकया अहन्तया अहन्तया अधरम् अदधाम् एकया अहन्तया तसद्वितीय इदन्ता वर्ज्यम् इदन्ता संकोच स्पर्शरहिताया पूर्णाहन्तायाः स्पारः सन्तमस्मि हृदयरन्ध्रे हृदयकमले तम् आनतः तम् आनतोऽस्मि। तो यस्य योजनो भवति यश्च ताभ्यां पृथक्क्रियो क्रियो भिन्नरूपो जनो भविष्यति। अत्र अस्य व्याख्यापि अतीव रमणीया वर्तते। त्रिकाला अनवच्छिन्नं परमेश्वरं निरूप्य तदनन्तरं त्रिकालेषु त्रिकालव्याप्तं परमेश्वरं हृदयकमले हृदय यत्पुरा सख्यः न अमुना हि दृश्यते तत्र एकान्ततः ये शिवात्मैक्यं विच्छन्ति शिवं स्वात्मा भेदेन अभ्युपगन्तुम् इच्छन्ति तेषां कृते भेदादि संकोचरहितः शिवः। इदानीं ये किञ्चित् षडध्वपितरौ श्रये तत्र अधिकारतारतम्येन यह साक्षात् शिवं स्वात्मा भेदेन प्रकाशात्मनं नित्यशुद्धबुद्धस्वरूपं स्वप्रकाशात्मानं ससंविदाकारं शिवं अभ्युगन्तुं न शक्नुवन्ति तेषां कृते तत्र प्रक्रियादिदशासु प्रक्रिया षडध्वरीत्या षडध्वपितरौ श्रये इत्यादि रीत्या किञ्चित् भेदाग्रहम् अवलम्ब्य प्रतिपादनं। इदानीं हृदयकमले पुरा सख्यः नमूना हि दृश्यते हृदयकमले अविद्यया आच्छन्नं यत् शिवतत्त्वम् आसीत् यद्य अविद्यायाम् अवच्छिन्नं शिवतत्त्वम् और स्वप्रकाशात्मा शुद्धं शिवतत्त्वम् उभयोः यत् सख्यम् आसीत् तस्य हानि प्रसङ्गम् उत्थाय इदानीं ये तत्र अनधिकृता सात्मा भेदेन अभ्युपगन्तुं ये अनधिकृता यद्वा शक्तिपातादिविधौ यद्वा बहिर्मुखतया तेषाम् उपकाराय इदानीं किञ्चित् स्थूलं रूपं परमेश्वरस्य गुहा अवच्छिन्नं ध्येयाकारतामापन्नं रूपं प्रतिपादयिष्यति महाकविः। अस्य विवरणं विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्थावभासि। प्रणम्यते स्वामी चरण नमो नारायण प्रणम्यते स्वामी नमो नारायण प्रणाम स्वामी जी। नमो नारायण नमो नारायण। स्वामी चरण। नमो नमः। प्रणाम। नमो नमः। नमस्कार गुरु जी, कैसे हैं आप? जय आपकी कृपा है बस। You are central point of universe, as you know. You are knowing, I knowing also. Go ahead, love you deeply and respect you deeply. Without any words. You are all in all, you are central point of universe. This is my view. Go ahead, pranama, namo namah. नमस्कार। जय जय।